पुत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शीं शक्तिः शूं कीलकं शनैश्चर प्रीत्यर्थं जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी ग्रगस्तिस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरीदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सिद्धता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः आङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत्कवचं दिव्यं सौरेर्निर्मितं पुरा द्वादशाष्टाम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारद संवादे शनैश्चरकवचं